अथ चर्पट्पञ्जरिका स्तोत्रम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायातः कालक्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे अग्रे वह्नि पृष्ठे भानु रात्रौ चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवास तदपि न मुञ्चत्याशापाशः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः पश्चाद्धावति जर्जरदेहे वार्ता पृच्छति कोऽपि न गेहे भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे जटिलो मुण्डे लुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतशोकः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमर्चा तस्यायमकिं कुरुते चर्चां भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे बालस्तावत् क्रीडासक्त तरुणिस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः परे ब्रह्मणि कोऽपि न लग्नः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे वयसि गते कामविकारः शुष्के नीरे कासारः नष्टे द्रव्ये परिवारो ज्ञाते तत्त्वे संसारः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे नारीस्तनभरनाभिनिवेशम् मिथ्या माया मोहावेशं
एतन्मासवसादिविकारं मनसि विचारय वारं वारं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षते डुक्रुन्करणे गेयं गीतानाम सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयन दीनजनाय च वित्तं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षते डुक्रुन्करणे रथ्याचर्पटविरचितकण्ठ यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे मतवति वायो देहापाये भार्या बिम्बति तस्मिन् काये भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुन्करणे सुखतः क्रियते रामा भोगः पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षते डुक्रुन्करणे रथ्याचर्पटविरचितकण्ठः पुण्यापुण्यविवर्जितपन्थः नाहन्नत्वन्नायन् लोकस्तदपि किमर्थं क्रियते शोकः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षते डुक्रुन्करणे कुरुते गङ्गासागरगमनं द्वैतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षते डुक्रुन्करणे इति श्रीमच्छङ्कराचार्यविरचितं चर्पटपञ्जरिका स्तोत्रं सम्पूर्णम्।